हरि ओम। गणानां त्वा गणपतिग्गो हवामहे प्रियाणां त्वा प्रियपतिग्गो हवामहे निधीनां त्वा निधिपतिग्गो हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्मा श्वेतांगं श्वेतवस्त्रं सितकुसुमगणैः पूजितं श्वेतगन्धैः क्षीराब्धौ रत्नदीपैः सुरनरतिलकं रत्नसिंहासनस्थं दौर्भिः पाशाङ्कुशाब्जा भयवरददं चन्द्रमौलिं त्रिनेत्रम् ध्यायेत् शान्त्यर्थमीशा गणपतिममलं श्रीसमेतं प्रसन्नं गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सद्गुरु साईनाथ चरणकमलेभ्यो नमः। सायं पूजनार्थे चन्दनं समर्पयामि। चन्दनस्योपरि अलङ्कारार्थे अक्षतान् समर्पयामि। अहिरिव भोगैः पर्येति बाहुञ्जाय हेतिं परिबाधमानः हस्तघ्नो विश्वाभ्ययूनानि विद्वान् पुमान् पुमाग्गो सम्परिपादु विश्वताः हरिद्रां कुङ्कुमं नानापरिमलसौभाग्यद्रव्याणि समर्पयामि। माल्यादीनि सुगन्धीनि मालत्यादीनि वै प्रभो मया ऋतानि पूजार्थं पुष्पाणि प्रतिगृह्यताम्। सेवन्तिका बकुलचम्पकपाटलाब्जैः पुन्नागजातिकरवीररसालपुष्पैः बिल्वः प्रवालतुलसीदलमालतीभिः स्वां पूजयामि जगदीश्वर मे प्रसीद। ऋतुकालोद्भवपुष्पं समर्पयामि। सायंकाले उपहारनैवेद्यं निवेदयामि।